श्री स्वयं भगवद्वाष्टकम् स्वजन्मन्यैश्वर्यं बलमिह वदे दैत्यविततेर्यशः प्रातत्राणे यदुपरि महासम्पदमदात् परज्ञानं जिष्णौ मुशलमनु वैराग्यमनुयो भगैः षड्भिर्पूर्णः स भवतु मुदे नन्दतनयः चतुर्बाहुत्वं यः स्वजनि समये यो मृदशने जगत्कोटिं कृच्छ्यन्तरपरिमितत्वं स्ववपुषः दधिस्फोटे ब्रह्मण्यतनुत परानन्ततनुतां महेश्वर्यं पूर्णः स भवतु मुदे नन्दतनयः बलं भक्त्यां दन्तच्छद्दनवरयोः केशिनी नृगे निरूपे ब्राह्मो रङ्गे फणिनि वपुषुः कंसमरुतोः गिरित्रे दैत्येष्वप्यतनुत निजास्रस्य यदतो महोजोभिः पूर्णः स भवतु मुदे नन्दतनयः असङ्घातो गोप्यो व्रजभुवि महिष्यो यदुपुरे सुताः प्रद्युम्नाद्याः सुरतरुसुधर्मादिचदनं बहिर्द्वारि ब्रह्माद्यापि बलिवहं स्तौति यदतः श्रियां पूरैः पूर्णः स भवतु मुदे नन्दतनयः यतो दत्ते मुक्तिं रिपुवि ततये यन्नरजनिर्विजेता रुद्रादेरपि नतजनादीन इति यत् सभायां द्रौपदा वरकृदचि पूज्यो नृपमुखे यशोभिस्तत्पूर्णः स भवतु मुदे नन्दतनयः न्यदाद्गीतारत्रं त्रिजगततुलं यत्प्रियसखे परं तत्त्वं प्रेम्णोद् भव परमभक्ते च निगमं निजप्राणप्रेष्ठास्वपि रसभृतं गोपकुलजा स्वतो ज्ञानैः पूर्णः स भवतु मुदे नन्दतनयः कृतागस्कं व्याधं सतनुमपि वैकुण्ठमनयन् ममत्वस्यैकाग्रानपि परिजनान् हन्तविजहौ यदोप्येते श्रुत्वा दुवतनुतयोक्तास्तदपि हा स्ववैराग्यैः पूर्णः स भवतु मुदे नन्दतनयः अजत्वं जन्मित्वं रतिरतितेहारहि तथा सलीलत्वं व्याप्तिः परिमितिरहं ताममतयोः पदे त्यागात्यागा भूभयमपि नित्यं सदुररि करोतीशः पूर्णः स भवतु मुदे नन्दतनयः समुद्यत्सन्देहज्वरशतहरं भेषजवरं जनो यः सेवेत प्रतितभगवत्वाष्टकमिदं तदैश्वर्यस्वादैः स्वदीयमतिवेलं सरसयन् लभेतासो तस्य प्रियपरिजानानुप्यपदवीम् इति श्रीविश्वनाथचक्रवर्तिर्ठक्कुरविरचितस्त अमृतलहर्यां श्री स्वयं भगवद्वाष्टकं सम्पूर्णम्।